श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ पञ्चदशोऽध्यायः 15வது अध्यायं पाण्डवर्गळ देवलोकं सेल्लुदल्। सूत उवाच एवं कृष्णसखः कृष्णो भ्रात्रा राज्ञा विकल्पितः नानाशङ्कास्पदं रूपं कृष्णविश्लेषकर्षितः शोकेन शुष्यद्वदनः हृत्सरोजो हतप्रभः विभुं तमेवानुध्यायन् नाशक्नोत् प्रतिभाषितुं कृच्छ्रेण संस्तभ्य शुचः पाणिनामृज्य नेत्रयोः परोक्षेण समुन्नद्धप्रणयोत्कण्ठ्यकातरः सख्यं मैत्रीं सौहृदं च सारथ्यादिषु संस्मरन् नृपमग्रजमित्याह बाष्पद्गतया गिरा। अर्जुन उवाच वञ्चितोऽहं महाराज हरिणा बन्धुरूपिणा येन मेऽपहृतं तेजो देवविस्मापनं महत् यस्य क्षणवियोगेन लोको ह्यप्रियदर्शनः उक्थेन रहितो ह्येष मृतकः प्रोच्यते यथा यत्संश्रया द्रुपदगेहम् उपागतानां राज्ञां स्वयंवरमुखे स्मरदुर्मदानां तेजो हृदं खलु मयाभिहतश्च मत्स्यः सज्जीकृतेन धनुषाधिगता च कृष्णा यत्सन्दिधावहमुकाण्डवम् अग्नये धाम इन्द्रं च सामरगणं तरसा विजित्य लब्धा सभामयकृताद्भुतशिल्पमाया दिग्भ्यो हरन् नृपतयो बलिमध्वरेते यत्तेजसा नृपशिरोङ्घ्रिमहन्मकहार्थे आर्योनुजस्तव गजायुतसत्त्ववीर्यः सेनाहृताः प्रमथनातमखाय भूपा यन्मोचितास्तदनयन् बलिमध्वरेते पत्न्यास्तवादिमखक्लृप्तमहाभिषेकश्लाघिष्टचारुकभरं हितवैसभायां स्पृष्टं विखीर्य पदयोः पतिताश्रुमुख्या यस्तत्स्त्रियो कृतः तेष विमुक्तकेशाः यो नो जुगोपवनमेत्य दुरन्तकृच्छ्राद् दुर्वाससोरिरचितादयुताग्रभुग्यः शाकान्नशिष्टमुपयुज्य यतस्त्रिलोकीं तृप्तां ममंस्तसलिले विनिमग्नसङ्घः यत्तेजसाथ भगवान् युधिशूलपाणेर्विस्मापितः स गिरिजोऽस्त्रमदान्निजं मे अन्येऽपि चाहममुनैव कलेवरेण प्राप्तो महेन्द्रभवने महदासनार्धं तत्रैव मे विहरतो भुजदण्डयुग्मं गाण्डीवलक्षणमरातिवधाय देवाः सेन्द्राश्रिता यदनुभावितमाजमीढ तेनाहमद्य मुषितः पुरुषेण भूम्ना यद्बान्धवः कुरु बलाब्धिम् अनन्तपारं एको रथेन ततरेहमतार्य सत्वं प्रत्याहृतं बहुधनं च मया परेषां तेजास्पदं मणिमयं च हृदं शिरोभ्यः यो भीष्मकर्णगुरुशल्यचमूष्वदभ्र राजन्यवर्यरथमण्डलमण्डितासु
अग्रे चरो मम विभोरथयूतपानाम् आयुर्मनांसि च दृशा सह ओज आर्चत् यद्दोषुमाप्रणिहितं गुरुभीष्मकर्ण नप्तृत्रिगर्दशलसैन्दवबाह्लिकाद्यैः अस्त्राण्यमोघमहिमानि निरूपितानि नोपस्पृशोर्नृहरिदासं निवासुराणि सौत्ये वृतः कुमतिनात्मद ईश्वरो मे यत्पादपद्ममभवाय भजन्ति भव्याः मां श्रान्तवाहमरयोरथिनो भुविष्ठं न प्राहरन्यदनुभावनिरस्तचित्ताः नर्मान्युदाररुचिरस्मितशोभितानि हे पार्थ हेऽर्जुन सखे कुरु नन्दनेति सञ्जल्पितानि नरदेव हृदि स्पृशानि स्मर्तुर्लुठन्ति हृदयं मम माधवस्य शय्यासनाटनविकर्थनभोजनादिषु ऐक्याद्वयस्य ऋतवानिति विप्रलब्धः सख्युः सखेव पितृवत्तनयस्य सर्वं सेहे महान्महितया कुमतेरगं मे सोऽहं नृपेन्द्ररहितः पुरुषोत्तमेन सख्याः प्रियेण सुहृदा हृदयेन शून्यः अध्वन्युरुक्रमपरिग्रहमङ्गरक्षन् गोपैरसद्भिरबलेव विनिर्जितोऽस्मि तद्वै धनुस्तैशवः हयास्ते सोऽहं रथी नृपतयो यत आनमन्ति सर्वं क्षणेन तदभूतसदीशरिक्तं भस्मन् हुतं कुहकरादमिवोक्तमूष्यां राजन्स्त्वयाभिपृष्टानां सुहृदां नः सुहृत्पुरे विप्रशापविमूढानां निघ्नतामुष्टिभिर्मितः आरुणीमदिरां पीत्वा मदोन्मथितचेतसाम् अजानतामिवान्योन्यं चतुःपञ्चावशेषिताः प्रायेणैतद्भगवत ईश्वरस्य विचेष्टितं मिथो निघ्नन्ति भूतानि भावयन्ति च यन्मिथः जलौकसां जले यद्वन्महान्तो दन्त्यनीयसः दुर्बलान् बलिनो राजन्महान्तो बलिनो मितः एवं बलिष्ठैर्यदुभिर्महद्भिरितरान् विभुः यदुभिरन्योन्यं भूभारान् सञ्जहारः देशकालार्थयुक्तानि हृत्तापोपशमानि च हरन्ति स्मरतश्चित्तं गोविन्दाभिहितानि मे सूत उवाच एवं चिन्तयतो जिष्णोः कृष्णपादसरोरुहं सौहार्देनातिगाढेन शान्तासीर्विमला मतिः वासुदेवाङ्घ्र्यनुद्यानपरिब्रह्मितरंहसा भक्त्या निर्मथिताशेषकषायदिशनोऽर्जुनः गीतं भगवता ज्ञानं यत्तत्सङ्ग्राममूर्धनि कालकर्मतमोरुद्धं पुनरत्यगमद्विभुः विशोको ब्रह्मसम्पत्या संचिन्नद्वैतसंशयः लीनप्रकृतिनैर्गुण्यात् अलिङ्गत्वादसम्भवः निशम्य भगवन्मार्गं संस्थां यदुकुलस्य च स्वपथाय मतिं चक्रे निभृतात्मा युधिष्ठिरः तथाप्यनुसृत्य धनञ्जयोदितं
नाशं यदूनां भगवद्गतिं च ताम् एकान्तभक्त्या भगवत्यधोक्षजे निवेशितात्मो पररामसंस्मृतेः यया हरद्भुवो भारं तां तनुं विजहावजः कण्टकं कण्टकेनेव द्वयं चापि श्रुतिः समम् यथा मत्स्यातिरूपाणि दत्ते जह्यात्यथा नटः बुभारक्षपितो येन जहौ तच्च कलेवरं यदा मुकुन्दो भगवान् इमां महीं जहौ स्वतन्वा श्रवणीयसत्कथः तदा हरे वा प्रतिबुद्धचेतसाम् अधर्महेतुः कलिरन्ववर्तत युधिष्ठिरस्तत्परिसर्पणं बुधः पुरे च राष्ट्रे च गृहे तथात्मनि विभाव्य लोभानृतजिह्मजिहिंसनात् अधर्मचक्रं गमनाय पर्यदात् स्वराट् पौत्रं विनयिनम् आत्मानः सुसमं गुणैः तोयनीव्यापतिं धूमेः अभ्यषिञ्चत् गजाह्वये मधुरायां तथा वज्रं शूरसेनपतिं ततः प्राजापत्यां निरूप्येष्टिम् अग्निनपिबदीश्वरः विसृज्य तत्र तत्सर्वं दुकूलवलयादिकं निर्ममो निरहङ्कारः सञ्छिन्नाशेषबन्धनः वाचं जुहाव मनसि तत्प्राण इतरे च तं मृत्यावपानं सोत्सर्गं तं पञ्चत्वे ह्यजोहवीत् त्रित्वे हुत्वाथ पञ्चत्वं तच्चैकत्वे जुहोन्मुनिः सर्वमात्मन्यजुहवीत् ब्रह्मण्यात्मानमव्यये निरवासा निराहरो बद्धवाङ्मुक्तमूर्धजः दर्शयन्नात्मनो रूपं जडोन्मत्तपिशाचवत् अनपेक्षमानो निरगात् अशृण्वन् बधिरो यथा उदीचीं प्रविवेशाशां गतपूर्वां महात्मभिः हृदि ब्रह्मपरं ध्यायन्नावर्तेत यतो गतः सर्वे तमनुनिर्जग्मो भ्रातरः कृतनिश्चयाः कलीनाधर्ममित्रेण दृष्ट्वा स्पृष्टाः प्रजा भुवि ते साधुकृतसर्वार्था ज्ञात्वात्यन्तिकमात्मनः मनसा धारयामासुर्वैकुण्ठचरणाम्बुजं तद्ध्यानोद्रिक्तया भक्त्या विशुद्धदिशनाः परे तस्मिन्नारायणपदे एकान्तमतयो गतिम् अवापुर्दुरवापां ते असद्भिर्विषयात्मभिः विदूतकल्मषास्थाने विरजेनात्मनैव हि विधुरोऽपि परित्यज्य प्रभासे देहमात्ममान् कृष्णावेशेन तच्चित्तः पितृभिः स्वक्षयं ययौ द्रौपदी च तथा ज्ञाय पतीनाम् अनपेक्षतां वासुदेवे भगवते ह्येकान्तिमतिरापतम् यश्रद्धयैतद्भगवत्प्रियाणां पाण्डवसुतानाम् इति सम्प्रयाणं शृणोत्यलं स्वस्त्ययनं पवित्रं लब्ध्वा हरौ भक्तिमुपैति सिद्धिम् इति श्रीमद्भागवते महापुराणे पारमहंस्या संहितायां प्रथमस्कन्धे पाण्डवस्वर्गारोहणं नाम